श्रीगुरुभ्यो नमः। भूषणसारः स्फोटनिर्णयः। पूर्वतनपाठे पदस्फोटविषये विवरणं जातम्। इदानीं वाक्यस्फोटविषये आरभ्यते। सुप्तिङन्तचयरूपवाक्यस्यापि तत् आह। वाक्यस्फोटः कुत्र? सुप्तिङन्तचयरूपवाक्यस्यापि तत्। वाक्यं किं रूपं? सुबन्ततिङन्तचयरूपं वाक्यं। चयः समुदायः। सुबन्तस्य तिङन्तस्य च यदा कश्चन चयः समुदायः तदानीमेव अन्ततो गत्वा यदि एकं वाक्यं तर्हि तत्र अन्ततो गत्वा एकं सुबन्तं स्यात्, एकं तिङन्तं स्यात्। यदि केवलं सुबन्तं विद्यते तदानीं तत् न वाक्यं। यदि केवलं तिङन्तं तदानीमपि तत् न वाक्यं। यदा कदाचित् एकं तिङन्तं प्रयुज्यते तदानीं किञ्चित् सुबन्तम् अध्याहार्यं। यदा किञ्चित् सुबन्तमेव श्रूयते तदानीं किञ्चित् तिङन्तम् अध्याहार्यम्। एवञ्च सुप्तिङन्तचयरूपमेव वाक्यं। वाक्यस्यापि तत्, वाक्यस्यापि स्फोटः विद्यते इति वक्तव्यम्। अथवा वाक्येपि शक्तिः विद्यते इति स्वीकर्तव्यं। तत् वाक्येपि तत् नाम सा शक्तिः। हरेवेत्यादि दृष्ट्वा च वाक्यस्फोटं विनिश्चिनु। अर्थे विशिष्य संबन्धाग्रहणं चेत् समं पदे। लक्षणात् अधुना चेत् तत् पदेऽर्थे त्यस्तु तत् तथा। वदति हरेव विष्णोव इति प्रयुज्यते। वैयाकरणः जानाति हरे इति एकं पदं, सम्बोधनप्रथमान्तं पदम्। अव इति तावत् मध्यमपुरुष एकवचनान्तं तिङन्तं। हरे अव एङः पदान्तादति इति सूत्रेण तत्र पूर्वरूपं, पूर्वरूपसन्धिः। तेन हरे अव हरेव इति वैयाकरणः जानाति। परन्तु अवैयाकरणः न जानाति। यद्यपि किं न जानाति? हरे इति एकं सम्बोधनान्तं पदम् इति न जानाति। अव इति तिङन्तम् इत्यपि न जानाति। तथापि हरेव इत्युक्ते हे विष्णो मां पाहि इति एतादृश अर्थबोधः अवैयाकरणस्य भवति इति अङ्गीकर्तव्यं। विष्णोव इत्युक्ते शिशोः तथा भवति किल। शिशोः तावत् सामी कापात् इति माता वदति। सामी इति एकं पदं, कापाति इति एकं पदम् इति तथा विशेषज्ञानं नास्ति। तथापि अत्यन्तं शैशव अवस्थायां देवतायाः सन्निधौ एवं वक्तव्यम् इति ज्ञानं तस्य विद्यते। अस्य वाक्यस्य ए सामी न कापात् इति अस्य वाक्यस्य अस्मिन् अर्थे शक्तिः विद्यते इति सः जानाति। पदं किं वा सुबन्तं किं वा तिङन्तम् इति न जानाति। तथापि बोधः भवति। हरेवेत्यादि दृष्ट्वा एवं लोके व्यवहारः अस्ति वा? तर्हि वाक्यस्फोटं विनिश्चिनु। वाक्यस्फोटः इति कश्चन विद्यते इति निश्चयं कुरु। विनिश्चिनु इत्युक्ते वाक्यस्य अर्थबोधाय वाक्ये पृथक् शक्तिः इति। पृथक् कोडिङ्ग् कर्तव्यं तत्र। सम्पूर्णवाक्ये सम्पूर्णवाक्यस्य सम्पूर्ण अर्थे सम्बन्धः विद्यते इति तथा कोडिङ्ग् कर्तव्यम्। शक्तिः वाक्यस्फोटे शक्तिः वर्तते इति वक्तव्यं। वाक्ये शक्तिः इति नाम वाक्येन यः स्फोटः अभिव्यक्तः। तत्र वाक्यस्फोटः इत्युक्ते स्फोटे एव किल शक्तिः। अर्थबोधकत्वं तस्यैव भवतु। एवञ्च वाक्यस्फोटे या शक्तिः विद्यते सा एव वाक्ये स्वीक्रियते। लोकः तावत्
इदानीं सेल्फोन् मध्ये भाषणं करोति लोकः। अमेरिका मध्ये माता विद्यते, माता ब्रवीति इत्येव सः वदति। वस्तुतः माता ब्रवीति वा, मध्ये अन्यत् बहु विद्यते। तस्य ध्वनिः तावत् अन्येन तस्य यन्त्रेण स्वीक्रियते, तेन यः ध्वनिः स्वीक्रियते सः अन्यत्र ट्रान्स्फ़र् क्रियते, सुदूरं गत्वा आगत्य तदनन्तरमेव अत्र प्राप्नुं, तत्सर्वं सः वदति वा? माता वदति इत्येव वदति, एवं किल? यद्यपि माता वदति इत्युक्ते इदानीं यः ध्वनिः श्रूयते सः मातुः ध्वनिः इति सः वदति। वस्तुतः मातुः ध्वनिः नास्ति, यतः मातुः ध्वनिः अन्यत्र सङ्क्रान्तिपूर्वकम् इदानीम् आगतः सः ध्वनिः। एवं च स एव ध्वनिः इति न वक्तुं शक्यते। तस्य ध्वनिः तादृशबलं विद्यते वा मातुः? अमेरिकातः भारतदेशपर्यन्तं यथा वा शृणुयात् तथा वक्तुं न किञ्चिदेव सा वदति। तं ध्वनिं स्वीकृत्य तं ध्वनिम् अन्यत्र किञ्चित् कुत्रचित् संस्थाप्य तत् केनापि प्रकारेण परिवर्त्य एवमेव अङ्गीकर्तव्यं। टेक्निकल् रीत्या वयं किं नाम इति न जानीमः, परन्तु प्रायः एवमेव तद्वत् यद्यपि स्फोटे एव शक्तिः, तथापि वाक्ये शक्तिः इति अस्माभिः अत्र व्यवह्रियते। परन्तु परमार्थतः शक्तिः कुत्र? स्फोटे एव। अत एव पश्यतु, वाक्यस्फोटं विनिश्चिनु इत्येव वदति, वाक्ये शक्तिं विनिश्चिनु इति न वदति। किं वदति? हरेवेत्यादि च दृष्ट्वा वाक्यस्फोटं विनिश्चिनु इत्युक्ते वाक्यत्वेन यः अभिमतः, वाक्यमिति किञ्चित् नास्ति, वाक्यत्वेन अस्माभिः कश्चन वर्णसमुदायः बुद्ध्या स्मृत्या स्वीकृतः अस्ति, तादृशवाक्यात् यः स्फोटः अभिव्यक्तः तत्रैव स्फोटे शक्तिः इति विनिश्चिनु। तर्हि वाक्यस्फोटः विद्यते, न केवलं वर्णस्फोटः, न केवलं वाक्यस्फोटः, पदस्फोटः, अपि तु वाक्यस्फोटोऽपि विद्यते इति विनिश्चिनु। हरेवेत्यादि दृष्ट्वा च वाक्यस्फोटं विनिश्चिनु। अर्थे विशिष्य सः अन्यः विषयः। हरेव विष्णोव इत्यादौ पदयोः एङः पदान्तादति एकादेशे अवगतं वा सति न तद्विभागः सुज्ञानः ज्ञातुम् अशक्यः इत्युक्ते हरेव इति सन्धौ कृते हरे इति एकं पदम् अव इति एकं पदम् इति सम्यक् ज्ञातुं न प्रभवामः। अवैयाकरणः इत्येकादेशे सति न तद्विभागः सुज्ञानः नैव ज्ञातुं शक्यः। तथा च प्रत्येकं पदाज्ञानेऽपि प्रत्येकं पद अज्ञानेऽपि इत्युक्ते हरे इति एकं पदम् अव इति एकं पदम् इति अज्ञाने अपि समुदायशक्तिज्ञानात् समुदाये काचन शक्तिः विद्यते इति शक्तिग्रहः विद्यते। शक्तिज्ञानं नाम शक्तिग्रहः अस्य विद्यते। शक्तिग्रहात् यदि शक्तिग्रहः विद्यते तर्हि कालान्तरे शाब्दबोधः स्यात्। हरेव इत्यस्य तत्र किं हे विष्णो मां पाहि इत्येवं तस्य शाब्दबोधः भवत्येव। शाब्दबोधात् तर्हि समुदाये अपि आवश्यकी शक्तिः, समुदाये शक्तिः आवश्यकी। अवगतं वा? वाक्यस्फोटः इति कश्चन अङ्गीकर्तव्यः इति सिद्ध्यति। सत्यं, वाक्यस्फोटः इति एकः किमर्थम् अङ्गीकर्तव्यः इत्युक्ते हरेव इत्यादौ तावत् अर्थ हवेव इत्यत्र सन्धिः भवति, तेन पृथक् पृथक् पदज्ञानमेव न भवति। यदि पृथक् पृथक् पदज्ञानं स्यात् तदानीमेव पदस्फोटः भवति। पदज्ञानस्य मार्गः एव नास्ति। किं कारणम् इत्युक्ते पदयोर्मध्ये सन्धिः आगतः, तेन तावत् मेर्ज् जातं, तथापि बोधः भवति। तर्हि सः बोधः कस्मात्?
पदसमुदायात् अनेक एवञ्च वाक्यात् एवञ्च प्रकृतिप्रत्ययेषु विशिष्य अज्ञायमानेष्वपि प्रकृतिप्रत्ययेषु पदविषये यथा वा पदस्फोटविषये अस्माभिः किं का युक्तिः प्रदर्शिता पदस्फोट अङ्गीकरणवेलायां पदस्फोटाङ्गीकारार्थं का युक्तिः प्रदर्शिता प्रकृतिं न जानाति प्रत्ययमपि न जानाति तथापि समुदायात् बोधः भवति तर्हि समुदायः किं रूपः पदरूपः एवञ्च पदस्फोटः अङ्गीकर्तव्यः इति यथा वा उक्तं प्रकृतिप्रत्ययेषु विशिष्य अज्ञायमानेष्वपि समुदायव्युत्पत्त्याबोधात् समुदायव्युत्पत्तिः नाम का समुदायः कश्चन कः समुदायः रामः घटं घटेन इति समुदायः समुदायव्युत्पत्तिः इत्युक्ते समुदायस्य घटकरणम् इति तस्मिन् अर्थे शक्तिः इत्येव जानाति घट इति प्रकृतिः इन अथवा येन अथवा न इति प्रत्ययः किमपि न जानाति अत एव विशिष्य अज्ञायमानेष्वपि प्रकृतिप्रत्ययेषु समुदायव्युत्पत्तिः विद्यते समुदायस्य समुदायार्थे शक्तिः इति एवं व्युत्पत्तिः विद्यते पदपदार्थसम्बन्धज्ञानमेव किमित्युच्यते व्युत्पत्तिः व्युत्पत्त्या बोधात् यदि व्युत्पत्तिः विद्यते इत्युक्ते शक्तिज्ञानं यदि विद्यते तर्हि कालान्तरे बोधः भवति तत्राप्यावश्यिका एव शक्तिः इति भावः आवश्यिका इत्येव किल विद्यते तथापि भवति आवश्यिका एव शक्तिः इति भावः शक्तिः तत्र आवश्यकी एव इत्युक्ते अत्र पदविषये उक्तं पदविषये इदानीं वाक्यस्फोटविषये एव विचारः एवञ्च इत्यारभ्य अनेन वाक्येन पदस्फोटे विषये किञ्चित् उक्तं पदस्फोटः आवश्यकः इत्यत्र अवगतं वा एवञ्च प्रकृतिप्रत्ययेषु विशिष्याज्ञायमानेष्वपि पदसमुदायव्युत्पत्त्या बोधात् तत्राप्यावश्यकैव शक्तिः इति भावः वस्तुतः इदं तावत् पदविषये पदस्फोटविषये एव तद्वत् वाक्यस्फोटविषये इति वस्तुतः पदैः पदार्थबोधवत् वाक्येन वाक्यार्थबोधः इति पदार्थशक्तिः पदेष्विव वाक्यार्थशक्तिः वाक्ये अभ्युपेया इति पदस्फोटवाक्यस्फोटौ व्यवस्थितौ सा वदति पदस्फोटवाक्यस्फोटौ व्यवस्थितौ इत्यस्य अयमर्थः एतादृशस्थले पदस्फोटः एव एतादृशस्थले वाक्यस्फोटः एव इति व्यवस्था कर्तव्या एवञ्च पदस्फोटः अपि व्यवस्थितः नियमितः वाक्यस्फोटः अपि व्यवस्थितः नियमितः कथं तत्र सर्वत्र स्फोटद्वयम् इति न यत्र तावत् पदम् इति एकं विद्यते इति न जानाति परन्तु बहुभ्यः शब्देभ्यः तस्य ज्ञानं भवति तदानीं वाक्यस्फोटः पदम् इति किञ्चित् विद्यते इति यदि सः जानाति तदानीं पदस्फोटः वस्तुतः पदैः पदार्थबोधवत् पदैः पदार्थबोधः यथा भवति तद्वत् इत्युक्ते कस्यचित् शब्दस्य ज्ञानं विद्यते कथं ज्ञानं सः शब्दः पदम् इति पदत्वेन तस्य शब्दस्य ज्ञानं विद्यते पदत्वेन यदि तस्य शब्दस्य ज्ञानं विद्यते तदानीं तत्र पदस्फोटः किमर्थं पदस्फोटः पदार्थबोधनाय पदस्फोटः तथा यथा त्वया अङ्गीक्रियते तथैव तद्वत् अत्रैव वाक् इदानीं पश्यतु शब्दः पदम् इति पदत्वेन यदा शब्दं जानाति तदानीं तस्मिन् शब्दे प्रकृतिः विद्यते प्रत्ययः विद्यते इति न जानाति
एवञ्च तस्मिन् सन्दर्भे वर्णस्फोटः नाङ्गीक्रियते, केवलं पदस्फोटः अङ्गीक्रियते। तद्वत् कश्चन शब्दः, शब्दसमुदायः, तत्र बहूनि पदानि सन्ति इति न जानाति, परन्तु शब्दसमुदायः इति जानाति, बोधः भवति। तर्हि तत्र कथं स्फोटः? वाक्यस्फोटः। किमर्थं? वाक्यार्थं किं बोधयितुं वाक्यस्फोटः। वस्तुतः पदैः पदार्थबोधवत् वाक्येन वाक्यार्थबोधः इति कारणात् पदार्थशक्तिः पदेषु इव, पदेषु पदार्थशक्तिः यथा अङ्गीक्रियते इव तद्वत् वाक्यार्थशक्तिः वाक्ये, तद्वत् वाक्यार्थेषु वाक्ये शक्तिः अभ्युपेया इति कारणात् पदस्फोट वाक्यस्फोटो व्यवस्थितौ। अवगतं के अधः पश्य व्यवस्थितौ इति प्रभाकारः। यत्र पदविभागसम्मोहः तत्रैव वाक्यशक्तिः यथा हरेव इत्यादौ। अवगतं वा? यत्र पदविभागसम्मोहः, इदानीं तावत् मया उपरि केनापि प्रकारेण उक्तम्, अधः व्याख्याकारः किञ्चित् अन्यथा वदति। सः किं वदति? यत्र पदविभागसम्मोहः तत्रैव वाक्यशक्तिः यथा हरेव इत्यादौ। यत्र न सम्मोहः यथा घटमानय इत्यादौ तत्र न वाक्शक्तिः इति न, किन्तु तत्रापि वाक्यशक्तिरेव इति व्यवस्था इति भावः इति अयं वदति। अयं किं वदति इत्युक्ते, पश्यतु, मया यदुक्तं तदेव, परन्तु अन्येन प्रकारेण वदति। मया किम् उक्तं? यः कश्चन अयं शब्दः पदम् इति पदत्वेन एकं शब्दं जानाति, तत्र पदस्फोटः इति। यत्र शब्दसमुदाये पदत्वेन तस्मिन् शब्दे अवयवत्वेन बहूनि पदानि सन्ति इति अनेकपदघटितत्वेन तं शब्दसमुदायं न जानाति, परन्तु शब्दसमुदायात् अर्थबोधः, तत्र वाक्यस्फोटः इति मया उक्तं। तदेव अन्येन प्रकारेण अन्यदपि सः वदति। मया तावत् हरेव विष्णोव इति उदाहृतं। तर्हि शिष्यः किं चिन्तयेत्? यस्मिन् सन्दर्भे शब्दसमुदाये वाक्यरूप शब्दसमुदाये अवयवत्वेन विद्यमानानां पदानां मध्ये अत्यन्तं सन्धिः दृश्यते इति कारणात् पूर्वत्र किं पदं परत्र किं पदम् इति ज्ञातुं न जानाति इत्युक्ते पदसम्मोहः भवति। तादृशस्थले वाक्यस्फोटः, तादृशस्थले एव वाक्यस्फोटः इति अयं ग्रन्थकारः अभिप्रैति इति कश्चन शिष्यः किम् अवगच्छेत्। अयं वदति न, तथा न। सम्मोहः इत्युक्ते उभयोः पदयोः अत्यन्तं सन्धिः भवतु वा न वा। कुत्रचित् सन्धिः भवति, कुत्र हरे वा विष्णो वा इत्यत्र तावत् पदद्वयसम्मोहः भवेत्, कुत्रचित् स्पष्टता भवेत्, कुत्र घटम् आनय इति। सर्वत्र घटम् आनय इति स्पष्टता भवतु, हरेव इत्यत्र पद अस्पष्टता, पदयोः अस्पष्टता भवतु। नाम उभयत्र पदज्ञानं यदि न स्यात् तर्हि वाक्यस्फोटः इत्युक्ते घटमानय इत्यत्र वैयाकरणः जानाति घटम् इति आनय इति, हरेव इत्यत्रापि वैयाकरणः जानाति हरे अव इति। तदञ्च तत्र पदद्वयं तत्र सन्धिः जातः इति जानाति। एवञ्च तद्विषयेन अवैयाकरणविषये हरेव इत्यत्रापि पदद्वयं विद्यते इति न जानाति, घटमानय इत्यत्रापि न जानाति। एवञ्च तस्यापि विषये किं वाक्यस्फोटः। उपरि पश्यामः तत्र शिशुविषये इदं सङ्गच्छते। नाम
अन्यत्र पश्यामः व्यवस्थिताविति यत्र पदविभागसम्मोहः तत्रैव वाक्यशक्तिः यथा हरेव इत्यादौ यत्र न सम्मोहः यथा घटमानय इत्यादौ तत्र न वाक्यशक्तिः इति न किन्तु तत्रापि वाक्यशक्तिरेव इति व्यवस्था इति भावः एवञ्च तत्र वाक्यस्य काचन शक्तिः विद्यते इति अङ्गीकर्तव्या किमर्थम् इति अनन्तरं पश्यामः पदसमूहः स्यात् तर्हि तत्र वाक्यादेव अर्थबोधः किमर्थं पश्यामः अन्यथा पदविभागसम्मोहस्थले पदानामेव वाक्यार्थबोधकत्वे सति इत्यर्थः पश्यतु किमर्थम् एवम् अङ्गीकर्तव्यम् यस्य तावत् इत्युक्ते यः जानाति किं जानाति वाक्यम् इत्युक्ते शब्दसमुदायः कश्चन विद्यते तत्र घटमानय इति वा भवतु हरेव इति वा भवतु सर्वत्र घटम् इति पदं विद्यते आनय इति पदं विद्यते इति वैयाकरणः जानाति एवञ्च वैयाकरणविषये पदस्फोटः एव अवैयाकरणविषये एव वाक्यस्फोटः इति यदि अङ्गीकुर्मः तद्वदेव वैयाकरणः जानाति घटम् इत्यत्र घट इति प्रकृतिः अम् इति प्रत्ययः इति वैयाकरणः जानाति अवैयाकरणः एव घटम् इत्यत्र का प्रकृतिः कः प्रत्ययः इति न जानाति तर्हि अवैयाकरणविषये एव पदस्फोटः वैयाकरणविषये वर्णस्फोटः एव इति यदि अङ्गीकुर्मः तर्हि किं भवति वैयाकरणविषये वर्णस्फोटः एव इति स्यात् सर्वत्र वैयाकरणविषये वर्णस्फोटः एव इति स्यात् वैयाकरणविषये पदस्फोटः एव न स्यात् वाक्यस्फोटः एव न स्यात् इति स्यात् सत्वात् इति स्यात् यतः सः वैयाकरणः इति स्यात् तथा यदि सर्वथा अङ्गीकुर्मः किं भवति तर्हि अन्यथा घटः कर्मत्वम् आनयनं कृतिः इत्यादौ तादृशव्युत्पत्तिरहितस्यापि किं बोधप्रसङ्गः अवगतं वा घटमानय इति वक्तव्यं तर्हि वर्णस्फोटः एव किल त्वया अङ्गीक्रियते पश्यतु एतावत्पर्यन्तं वर्णस्फोटः नाम कः किमर्थम् अङ्गीकर्तव्यः इति आरम्भकाले प्रतिपादनार्थम् एतत् सर्वं मया उक्तं पदस्फोटः नाम कः किमर्थं सः अङ्गीकर्तव्यः वर्णस्फोटापेक्षया कस्मिन् अंशे तस्य वैलक्षण्यं विद्यते इति तदर्थम् आरम्भस्तरे मया किञ्चित् प्रतिपादितं वाक्यस्फोटः नाम कः पदस्फोटापेक्षया वाक्यस्फोटः किमर्थम् अङ्गीकर्तव्यः तदपेक्षया किं वैलक्षण्यम् इति आरम्भस्तरे प्रतिपादनार्थं मया एतत् सर्वम् उक्तं परन्तु एतदेव अयमेव विषयः अयमेव सिद्धान्तः इतः किमपि नास्ति इति यदि एवं रीत्या यदि अङ्गीकुर्मः तर्हि कः क्लेशः इति पृष्टे घटम् आनय इत्युक्ते वैयाकरणस्य किं ज्ञानं विद्यते घट इति प्रकृतिः अम् इति प्रत्ययः इति ज्ञानं विद्यते घट इति प्रकृतेः कः अर्थः घटः इति अर्थः अम् इति प्रत्ययस्य कः अर्थः कर्मत्वम् इति अर्थः कर्मत्वं घटः भवतु सत्यं इदानीम् अत्र ग्रन्थानुरोधेन पश्यामः घटः कर्मत्वं तदनन्तरम् आनयनं कृतिः आनय इत्यत्र आनयनं धातुः अर्थः कृतिः इत्यर्थः एवमुक्तेपि घटमानय इत्यस्मात् यः बोधः सः बोधः अस्मादपि स्यादिति स्यात् तथा लोके न दृश्यते घटमानय इत्युक्ते एव घटकर्मकम् आनयनम् इत्येवं बोधः घटः कर्मत्वम् आनयनं कृतिः इत्युक्ते घटकर्मकम् आनयनम् इति बोधः लोके नास्ति
तर्हि पश्यतु, विविच्य विविच्य यदि पश्यामः इत्युक्ते पृथक्कृत्य यदि पश्यामः तर्हि समुदायः विभागः एतदुभयं समानम् इतिवत् प्रतीयते, परन्तु तथा नास्ति। कुत्र? घटम् आनय, घट अम्म, आनी सिप् इत्युक्ते घट इत्यस्य घटः अर्थः। इदानीं कः पक्षः? वर्णस्फोटपक्षः। वर्णस्फोटः एव पर्याप्तः इत्युक्ते घट इत्यस्य घटः इत्यर्थः। अम् इत्यस्य कर्मत्वम् इत्यर्थः, आनी इत्यस्य आनयनम् इत्यर्थः, सिप् इत्यस्य कृतिः इत्यर्थः। एवञ्च स एव अर्थः शब्दान्तरैः उच्यते, ते एव अर्थाः अन्यैः शब्दैः उच्यन्ते। तर्हि शब्द अर्थः समानः एव, अर्थाः समानाः एव, शब्दाः एव भिन्नाः इति कृत्वा उभयत्र बोधः समानः स्यात्। समानः न दृश्यते। घटः अम् इत्युक्ते घटकर्म इति, आनय इत्युक्ते घटकर्मकम् आनयनम् इत्येवं भवति। तर्हि पृथक् पृथक् अवयवप्रयोगे सति यः बोधः भवति तदपेक्षया विलक्षणः इत्युक्ते कस्मिंश्चित् अंशे विलक्षणः कश्चन बोधः घटम् इति समुदायात् भवति। विलक्षणः कश्चन बोधः घटमानय इति समुदायात् भवति। एवञ्च वर्णस्फोटा यः अवैयाकरणः तस्य विषये एव पदस्फोटः, तस्य विषये एव वाक्यस्फोटः इति न। एतादृश शाब्दबोध उपपत्तये, शाब्दबोधोपपत्तये अस्माभिः समुदाये इत्युक्ते वर्णस्फोटापेक्षया पदे स्फोटः अङ्गीकर्तव्यः, पदस्फोटापेक्षया वाक्ये स्फोटः अङ्गीकर्तव्यः एव। अवगतं वा? एवञ्च आरम्भस्तरे एव मया उक्तम् इति। अन्यथा इत्युक्ते कः? एवं पृथक् वाक्यस्फोटः पृथक् यदि कश्चन नाङ्गीक्रियते तर्हि घटः कर्मत्वम् आनयनं कृतिः इत्यादौ तादृशव्युत्पत्तिरहितस्यापि बोधप्रसङ्गः। अवगतं वा? घटमानय इत्यत्र इव पदार्थानाम् उपस्थितौ सत्यपि तात्पर्यज्ञाने बोधाभावाच्च। इदानीं तदनन्तरम् अन्यः कश्चन वदति, ननु घटः घटमानय इत्युक्ते यथा वा घटकर्मकम् आनयनम् इति बोधः बहूनां जनानां भवति, तद्वत् ममापि बोधः कस्मात् भवति इति पृष्टे घटः कर्मत्वम् आनयनं कृतिः इति प्रयुक्ते अपि मम घटकर्मकम् आनयनम् इति बोधः भवति इति कश्चन वदति। किं कारणं? तस्य व्युत्पत्तिः तथा विद्यते। अरे அவங்க வீட்டிலே தோசை தான் இட்லின்னு சொல்லி கொடுத்துருக்காங்க, இட்லியை தோசைன்னு சொல்லி கொடுத்துருக்காங்க। विपरीत बोधः इति, विपरीत शक्तिग्रहः इति, विपरीत व्युत्पत्तिः इत्येवम् उच्यते। तत्र विपरीत व्युत्पन्नानाम् इत्येवं निर्देशाः आगच्छन्ति। तथा व्युत्पन्नानाम् इति आगच्छति। घटमानय इत्यत्र इव पदार्थानाम् उपस्थितिः अस्ति इति कश्चन वदति। तर्हि उपस्थितौ सत्यपि तात्पर्यज्ञाने बोधाभावाच्च। अवगतं वा? इत्युक्ते घटमानय इत्युक्ते यथा वा पृथक् पृथक् पदार्थानां बोधः भवति। कथं बोधः भवति? घटम् आनय इति वदति, तत्र घटः इति पदार्थबोधः, कर्म इति कर्मत्वम् इति पदार्थबोधः, आनयनम् इति पदार्थबोधः, कर्मत्वम् इति चतुर्णां पदार्थानां बोधः भवति। तद्वत् कुत्र इव
घटमानय इत्युक्ते यथा बोधः भवति तथा एव घटः कर्मत्वम् आनयनं कृतिः इत्युक्ते अपि भवति। पृथक् पृथक् पदार्थोपस्थितिः भवेन्नाम तथापि घटकर्मकम् आनयनम् इति एतादृशबोधः न भवेत्। तात्पर्यज्ञाने सत्यपि इत्युक्ते वस्तुतः अस्य वक्तुः कुत्र तात्पर्यं कस्य वक्तुः इत्युक्ते घटः कर्मत्वम् आनयनं कृतिः इति एकः वदति। अस्य वक्तुः कस्मिन् अर्थे तात्पर्यं विद्यते इत्युक्ते घटकर्मकम् आनयनम् इत्यर्थे तात्पर्यं विद्यते इति तात्पर्यज्ञानम् अस्य अस्ति। तात्पर्यज्ञाने सत्यपि घटकर्मकम् आनयनम् इति तादृशबोधः न भवति इति वदति। इत्युक्ते विपरीतव्युत्पन्नस्यापि एवं बोधः न भवति इति वदति अयं। मया इतः पूर्वं तावत् विपरीतव्युत्पन्नानां तथा बोधः भवेत् इति मया उक्तं किल। तत्र विपरीतव्युत्पन्नानि एतादृशबोधः तत् किं वदन्ति प्रत्ययप्रयोगे एव एवम् अन्वयबोधः भवति इति वदन्ति शास्त्रकाराः। यदि प्रकृत्युत्तरं कश्चन एवं प्रत्ययः भवेत् तदानीमेव प्रत्ययानां प्रकृत्यर्थान्वितस्वार्थबोधकत्वं बोधकत्वव्युत्पत्तेः इति वदन्ति। एवञ्च प्रत्ययानाम् इत्युक्ते प्रत्ययानामेव प्रकृत्यर्थान्वितस्वार्थबोधकत्वं। घटः कर्मत्वम् इत्यत्र कर्मत्वरूपः अर्थः प्रत्ययार्थः नास्ति, कर्मत्वम् इति शब्दार्थः पदस्य अर्थः। घटमानय इत्यत्रैव पदार्थानाम् उपस्थितौ कमा भवतु। घटमानय इत्यत्र इव घटः कर्मत्वम् आनयनं कृतिः इत्यत्रापि पदार्थानाम् उपस्थितौ सत्यपि तात्पर्यज्ञाने बोधाभावाच्च। तात्पर्यज्ञाने सत्यपि बोधाभावः इत्युक्ते बोधः न भवति इति निश्चित्य वदति अयं पङ्क्तिकारः, अयं ग्रन्थकारः इति भवति। அந்தந்த இடத்துல அவாவா ஒன்று அபிப்பிராயம் மாறிண்டே இருக்குது. நமக்கு டெக்ஸ்ட் அதனோட அர்த்தம் புரிஞ்சுக்கணும். एवञ्च अयं पङ्क्तिकारः एतत् पङ्क्तिकारः बोधाभावः इति वदति। तत्रैव घटकर्मकम् आनयनमिति बोधे अर्थविषयं न तथा नास्ति। अहं विपरीतव्युत्पन्नः। घटमानय इत्युक्ते यथा वा घटकर्मकम् आनयनमिति बोधः तथैव मम गृहे अस्माकं वदन्ति कयि कट् कलि ककुन् ककुन् कडु कवा इड्ली कोण्डुवा इत्यर्थः। एवं சில கேஷாம்சித் गृहे एवं व्यवहारः। அடுத்தவாள் உங்கள் காலத்தில் எப்படி நீங்கள் வந்து ஃப்ரெஞ்சு யூஸ் பண்ணுறீங்களோ அது மாதிரி உங்கள் காலத்தில் அப்படி தானடா நீங்கள் எல்லாருக்கும் ஃப்ரெஞ்சு தெரியும், ஆனால் யாராவது வந்தால் ஒன்று ஃப்ரெஞ்சில் பேச ஆரம்பிச்சிருவீங்க அப்படி தானே. தத்வத் तत्रैव घटकर्मकम् आनयनमिति बोधे घटार्थकप्रातिपदिकोत्तरं कर्मत्ववाचकविभक्तेः ततो धातोः ततः आख्यातस्य समभिव्याहारः कारणमिति कार्यकारणभावज्ञानवतः बोधात् तज्ज्ञानमपि हेतुः इति चेत् तर्हि सिद्धः वाक्यार्थस्फोटः। सः वदति, सः इत्युक्ते यं प्रति वयं पृच्छामः सः वदति। कं प्रति वयं पृच्छामः? घटः कर्मत्वम् आनयनं कृतिः इति अस्मादपि बोधः भवेत्। घटम् आनय इति अनेन घटः कर्मत्वम् आनयनं कृतिः इति अयं तावत् समः इति कश्चन वदति। तद्विषये अस्माभिः पृष्टं यद्यपि पृथक् पृथक् अर्थज्ञानं भवितुम् अर्हति कथं तथापि घटकर्मकमानयनमिति समूहरूप अर्थः न भवति। भवति इति यदि कश्चन वदेत् तर्हि क्लेशः। ननु अस्माकं गृहे एवमेव इति, परन्तु लोके सामान्यतया तथा न भवति इति विश्वासेन वयं वदामः। अत एव बोधाभावः इति निश्चित्य उक्तम्। अवगतं वा? बोधः न भवति किल। अतः केवलं वर्णस्फोटः न पर्याप्तः, ततोपि अतिरिच्य इत्युक्ते तत् त्यक्त्वा वर्णस्फोटं त्यक्त्वा पदार्थज्ञानार्थं
पदार्थज्ञानम् इति एकम् अपेक्ष्यते लोके। केवलं वर्णस्फोटः कार्यकारी नास्ति। यदि केवलं वर्णस्फोटः तर्हि तिलतण्डुलन्यायेन मिश्रणं न भवति, मिश्रणमेव न भवति, मिश्रणमेव न भवति। समूहालम्बनज्ञानम् इत्युक्ते तत्र समूहः अस्ति, तव ज्ञानं नास्ति इति। तत्र अत्र समूहः एव न सिद्ध्यति। तत् समूहालम्बनज्ञानविषये तावत् किं तदेव कर्मत्वं पृथक् पृथगेव, पृथक् पृथगेव शब्दः अर्थान् बोधयेत्। घटः अयं शब्दः किं करोति? घटरूपपदार्थं बोधयेत्। कर्मत्वम् अयं शब्दः तावत् कर्मत्वम् इति अयं शब्दः तावत् कर्मत्वम् इति अर्थं बोधयेत् तावदेव। इदं च कर्मत्वं घटनिष्ठम् इति तावत् तत्र बोधनार्थं कोऽपि नास्ति। एवं च यदि वर्णस्फोटमेव अङ्गीकुरुषे तर्हि तावत् पदस्फोटेन, यदि वर्णस्फोटमेव अङ्गीकुरुषे तर्हि घटकर्मकम् इति एकः पदार्थः किल, तस्य पदार्थस्य ज्ञानं नैव भवति, परन्तु तस्य पदार्थस्य ज्ञानम् अस्माकम् अपेक्ष्यते। तदर्थं वर्णस्फोटापेक्षया अन्यः पदस्फोटः अङ्गीकर्तव्यः इति अस्माभिः उक्तम्। सः किं वदति? ननु तव किम् अपेक्ष्यते? घटकर्मकम् आनयनम् इति किल, सः वदति यः वाक्यस्फोटः नास्ति, वाक्यस्फोटस्य अपेक्षा नास्ति, वर्णस्फोटः एव पर्याप्तः इति वक्तुम् आरब्धः, सः वदति किं वदति? ननु तव कीदृशबोधः अपेक्ष्यते? घटकर्मकम् आनयनम् इत्युक्ते घटपदार्थस्य कर्मपदार्थस्य अथवा कर्मत्वस्य च परस्परं सम्बन्धः स्यात्। घटकर्म इति एवं रूपस्य अर्थस्य आनयनरूपे पदार्थे सम्बन्धः स्यात्। एतत् किल तव अपेक्षते? वैयाकरणं प्रति सः पृच्छति। आम् इति वैयाकरणः वदति। तदर्थम् अन्यः कश्चन अपेक्ष्यते, अन्या काचन व्युत्पत्तिः अपेक्ष्यते। का व्युत्पत्तिः इत्युक्ते प्रकृतित्वेन घटपदार्थबोधिका काचन प्रकृतिः स्यात्। कर्मत्वबोधकः कश्चन प्रत्ययः स्यात्। तदानीमेव प्रत्ययार्थस्य प्रकृत्यर्थे अन्वयः भवति। तदनन्तरं तावत् कश्चन धातुः स्यात्, तदनन्तरं कश्चन तावत् प्रत्ययः स्यात्, तदानीमेव प्रत्ययार्थस्य धात्वर्थे अन्वयः स्यात्। एवं प्रयुक्ते एव पूर्वत्र प्रयुक्तस्य पदार्थस्य उत्तरपदार्थे अन्वयः इत्येवं कार्यकारणभावः अपेक्ष्यते। तादृशकारणानि न सन्ति। कुत्र? घटः कर्मत्वम् आनयनं कृतिः इत्यत्र एतादृशकारणानि यदि भवेयुः तदानीमेव तादृशकार्यं स्यात्। घटः कर्मत्वम् आनयनं कृतिः इत्यत्र तादृशकारणानि न सन्ति इति कारणात् तादृशकार्यं न भवति इति सः वदति। तं प्रति वैयाकरणः वदति तर्हि अयमेव विषयः मया वाक्यस्फोटः इति उक्तम्। एवञ्च एतादृश अर्थप्राप्तये, कीदृश अर्थप्राप्तये? घटकर्मकम् आनयनम् इति एतादृश अर्थप्राप्तये घटरूपपदार्थबोधिका काचन प्रकृतिः, कर्मरूप अर्थबोधकः कश्चन प्रत्ययः प्रयोक्तव्यः। तदनन्तरं तावत् आनयनरूप व्यापारबोधकः कश्चन धातुः। एवञ्च कृतिरूपपदार्थ कृतिः इति तेषां पक्षे तद्बोधकः प्रत्ययः इति एतेषां प्रयोगे एव परस्परम् अन्वयः। तेन घटकर्मकमानयनम् इति एवम् अर्थबोधः स्यात् इति यदि त्वं वदसि तर्हि अयमेव वाक्यस्फोटः इति नाम्ना मया उक्तं। तर्हि त्वया वर्णस्फोटम् अतिरिच्य वाक्यस्फोटः तस्मिन् अंशे तस्य अर्थस्य प्राप्तये त्वया तावत् स्फोटान्तरम् अङ्गीकर्तव्यमेव।
इतः पूर्वम् अस्माभिः कथं विचारः प्रस्तुतः इत्युक्ते वैयाकरण अवैयाकरणरीत्या अवैयाकरणः समुदायमेव जानाति, समुदाय अवयवीभूतं पदं न जानाति। अवैयाकरणः पदमेव जानाति, पद अवयवभूतं वाक्यं वर्णं न जानाति। अतः तद्विषये इदानीं तन्म न केवलं तत् एतादृश अर्थविशेषप्राप्तये अपि स्फोटविशेषः अङ्गीकर्तव्यः। पदात् यः अर्थविशेषः प्राप्यते तस्य अर्थविशेषस्य प्राप्तये पदस्फोटः अङ्गीकर्तव्यः इत्येव। अत्र एवं कार्यकारणभावस्वीकारे नाम यदि कश्चन प्रत्ययस्य अर्थः बोद्धव्यः तर्हि प्रत्ययः प्रयोक्तव्यः, नो चेत् घटः कर्मत्वम् अर्थः न केवलम् अर्थः, अन्वयः, प्रकृत्यर्थे प्रत्ययार्थस्य अन्वयः। तदर्थम् एवम् अत्र प्रत्ययानामेव प्रयोगे अपेक्षते, प्रत्ययानामेव प्रयोक्तत्वम् अपेक्षते इति उच्यते। घटः कर्मत्वम् इत्यत्र कर्मत्वम् इति पदं प्रयुक्तम् इति कारणादेव तस्य अर्थस्य प्रकृत्यर्थे अन्वयः नास्ति इति उच्यते। तर्हि घटः अम् कृ सिप् इति उच्यते चेत् तथा प्रयोगः न भवति किल। अम् इति प्रत्ययः तावत् शास्त्ररीत्या इदानीम् अम् इति अयं कश्चन इति कस्मात् जानाति? व्याकरणात्। व्याकरणे किं वदति? अम् इति प्रत्ययः कस्मात् भवति? प्रातिपदिकादेव भवति। तर्हि घटः इति प्रयोगः एव न भवति किल, प्रश्नः एव न सङ्गच्छते किल। अम् इति एकः विद्यते इति कथं जानीमः? व्याकरणात्। व्याकरणसूत्रं किं वदति? प्रातिपदिकात् अयं प्रत्ययः। प्रातिपदिकस्य स्वरूपं किं? घट इत्येव नास्ति किल। तस्याम् अवस्थायाम् इत्युक्ते यः वैयाकरणः कार्यं करोति तदानीं सः किं जानाति? घट इति एकं प्रातिपदिकं विद्यते, तस्य एकं प्रातिपदिकं विद्यते, तस्य प्रातिपदिकस्य अर्थः विद्यते इति निश्चित्य एव सः उपरि गच्छेत्। तर्हि तस्मिन् स्तरे, तस्मिन् अंशे, तस्मिन् समये, तस्याम् अवस्थायां तद्रीत्या वर्णस्फोटः विद्यते। ननु घट इति तावत् लोके डिक्षनरी इत्यादिकं अहम् अपश्यं, कुत्रापि घट इत्येव नास्ति। एवञ्च घट इति प्रातिपदिकमेव लोके नास्ति, एवञ्च तस्य अर्थः एव नास्ति। इत्युक्ते घट इत्यस्य अर्थवत्वं न सिद्ध्येत्। यदि अर्थवत्वं नास्ति तर्हि प्रातिपदिकत्वं न सिद्ध्यते, यदि प्रातिपदिकं नास्ति तर्हि प्रत्योत्पत्तिः न स्यात्। एवञ्च तस्मिन् अंशे यदा वा प्रक्रियां करोति, प्रक्रियाकालिकव्यवहारसिद्धये सः प्रकृतिं स्वीकुर्यात्, प्रकृतेः अर्थमपि स्वीकुर्यात्। प्रकृतेः अर्थः यदि सः स्वीकुर्यात् तर्हि वर्णस्फोटं सः स्वीकुर्यात्। एवञ्च शास्त्रप्रक्रियानिर्वाहार्थमेव वर्णस्फोटः। इदानीम् अत्र पश्यतु, तत्रैव घटकर्मकम् आनयनमिति बोधे इति बोधं प्रति इति बोधरूपकार्यं प्रति, बोधे इति सप्तम्याः अयमर्थः। यदि बोधः इष्टः अस्माकं भाषया बोधे इति बोधः यदि इष्टः तर्हि घटार्थकप्रातिपदिकोत्तरं, घटार्थकप्रातिपदिकं किं? घट इति। तदुत्तरं कर्मत्ववाचकविभक्तेः, कर्मत्ववाचिका विभक्तिः स्यात्। विभक्तेः इति तावत्पर्यन्तम् एकः विषयः। ततः तदुत्तरं कः स्यात्? धातोः। ततः धातोः परत्र आख्यातस्य समभिव्याहारः कारणम्। एवञ्च एतादृश मम तावत् साफ्ट् इति किञ्चित् अपेक्ष्यते, मृदु किञ्चित् भोजनार्थम् अपेक्ष्यते इति वदति, सः इड्ली कुर्यात्। मम मुरुमुरुमुरु इति यदि किञ्चित् अपेक्ष्यते तर्हि सः दोसे कुर्यात्। अपेक्षानुरोधनमेव किल। तव कीदृशपदार्थ अपेक्षा विद्यते? घटकर्मकम् आनयनम्। ओ एवं वा, तर्हि घटार्थकप्रातिपदिकं प्रयोक्तव्यम्, एवञ्च कर्मार्थकप्रत्ययः कश्चन प्रयोक्तव्यः। तथा प्रयुक्ते उभयोः अर्थयोः मेलनं भवति। तदनन्तरम् आनयन अर्थकधातुः प्रयोक्तव्यः। आनयनम् इति कृदन्तं न प्रयोक्तव्यम्, आनी इति धातुः प्रयोक्तव्यः। तदनन्तरं तावत् तिङ् प्रत्ययः प्रयोक्तव्यः। एवं प्रयुक्ते एव उभयोः
कनेक्षन् भवति सः टेक्नीशियन् वदति इल्या तत्र मिलित्वैव कर्तव्यः इति अत्र कारणं का एवमेव लोके लोकव्यवहारः विद्यते नाम कश्चन लोके घटमानय इत्युक्ते घटकर्मकमानयनम् इति बोधः दृश्यते पश्यतु इदानीं कम्बुग्रीवादिवत् पदार्थविषयक ज्ञानं प्रति घटः इति शब्दप्रयोगः कारणं कथं ज्ञायते इत्युक्ते लोकप्रयोगः एव यत्र कम्बुग्रीवादिवत् पदार्थविषयज्ञानम् अपेक्षते तर्हि न पटः इति प्रयुज्यते घटः इत्येव प्रयुज्यते अतः घटविषयकज्ञानं प्रति घटशब्दप्रयोगः कारणम् इति यथा वा अस्माभिः निर्दिश्यते तथैव घटकर्मकमानयनम् इति एतादृशशब्दबोधं प्रति घटमानय इति प्रातिपदिक प्रत्यय धातु प्रत्ययानां प्रयोगः अपेक्षते इति व्यवहारेण सिद्ध्यते इदानीं वाक्यं समापय तदनन्तरं तावत् मम तावत् वाक्यानुरोधेनैव मम पठनं चलति तत्रैव घटकर्मकमानयनमिति बोधे घटार्थकप्रातिपदिकोत्तरं कर्मत्ववाचकविभक्तेः ततः धातोः ततः आख्यातस्य च समभिव्याहारः कारणम् इति कार्यकारणभावज्ञानवतः बोधात् एवञ्च एतादृशकार्यकारणज्ञानं यस्य विद्यते तस्य एव एतादृशबोधः भवति यतः सः एवं रीत्या एव व्युत्पन्नः कथम् इत्युक्ते घटकर्मकमानयनम् इति यदि मम ज्ञानं स्यात् यदि अन्यस्य कस्यचित् ज्ञानं स्यात् तर्हि प्रातिपदिकप्रयोगः तदनन्तरं प्रत्ययप्रयोगः तदनन्तरं धातुप्रयोगः तदनन्तरम् आख्यातप्रयोगश्च कर्तव्यः एतादृशप्रयोगः एव कारणम् इति एवं रीत्या कार्यकारणभावज्ञानवतः बोधात् तज्ज्ञानमपि हेतुः तर्हि कार्यकारणज्ञानमपि हेतुः कार्यकारणमेव तत्र नास्ति तर्हि बोधः न कारणम् अस्ति कारणमेव नास्ति कारणमेव यदि नास्ति तर्हि बोधः न भवति कारणम् अस्ति परन्तु कारणज्ञानं नास्ति कारणत्वेन कारणज्ञानं नास्ति तदानीमपि बोधः न भवति अवगतं वा एवञ्च एतद् अपेक्षते इत्युक्ते तदेव वाक्यस्फोटः अपेक्षते इति मया उक्तं बोधात् तज्ज्ञानमपि हेतुः इति चेत् तर्हि सिद्धः वाक्यस्फोटः घटादिपदार्थबोधे बोधकतारूप पदशक्तिज्ञानकार्यकारणं कार्यकारणभावस्यैव विशिष्टवाक्यार्थबोधे पदसमभिव्याहाररूप वाक्यनिष्ठबोधकतारूप वाक्यशक्तिज्ञानस्यापि हेतुत्वकल्पनात् अयं सामान्यः विषयः इदानीं प्रथमं तावत् वर्णस्फोटविषये अस्माभिः चिन्तना कृता तदनन्तरं वर्णस्फोटः इति अयमेव पर्याप्तः इत्युक्ते तदानीम् अस्माभिः कः आक्षेपः कृतः तर्हि घटम् इति विद्यते घट इत्यस्य अर्थे घटः इति शब्दः प्रयुज्यते अम् इत्यस्य अर्थः कः कर्मत्वं तर्हि कर्मत्वम् इति प्रयुज्यते तदानीम् उभयोः सम्बन्धः भवति वा न भवति तदानीं किं वयं वदामः कीदृशबोधः अपेक्षते घटकर्म घटरूपं कर्म इत्येवम् अर्थः तादृशरीत्या अर्थः इत्युक्ते घटपदार्थस्य कर्मपदार्थस्य च एवं यदि अन्वयः अपेक्षते तर्हि प्रातिपदिकप्रयोगः तदुत्तरं प्रत्ययप्रयोगः एवं रीत्या पूर्वत्र प्रातिपदिकप्रयोगः उत्तरत्र प्रत्ययप्रयोगश्च स्यात् कारणत्वेन स्यात् इति कारणज्ञाने सत्येव एवं बोधः स्यात् इति बोधः स्यात् इति मया यथा उक्तं तथैव वाक्यविषयेपि इत्युक्ते केवलं पदमपेक्षते घटं पर्याप्तम् आनय पर्याप्तं वाक्यस्फोटः इति अन्यः कश्चन नापेक्षते इत्युक्ते तत्रापि किं घटम् इत्यस्मात् घटकर्म इति बोधः भवेत् आनयनम् इत्यस्मात् आनयनरूपकृतिः आनयनानुकूलाकृतिः इति बोधः भवेत् अनयोः पदार्थयोः इत्युक्ते घटकर्मकम् आनयनम् आनयनक्रियायां घटस्यैव कर्मत्वं घटस्य कर्मत्वेन अन्वयः एवञ्च आनयनकर्म घटकर्मकम् आनयनम् इति एवं यदि बोधः तर्हि तदर्थं किम् अपेक्षते पदसमभिव्याहारः
प्रथमं तावत् कर्मबोधकपदस्य प्रयोगः, तदनन्तरं क्रियाबोधक अथवा व्यापारबोधक अथवा आश्रयबोधक पदप्रयोगः अपेक्षते, तदुत्तरम् इत्येवं त्वया कारणं कल्पनीयं। तादृशकारणे सत्येव एतादृशकार्यस्य इत्युक्ते घटकर्मकमानैन्यम् एतादृश अर्थज्ञानरूपस्य कार्यस्य प्राप्तिः इति त्वया वक्तव्यं। तर्हि वाक्यस्फोटः अपेक्षते, तद्वदति पश्यतु। घटादिपदार्थबोधे बोधकतारूपपदशक्तिज्ञान कार्यकारणभावस्य इव बोधकतारूप पदशक्तिः पदशक्तिः नाम का इत्युक्ते बोधकता एव पदशक्तिः इत्युच्यते। पदं बोधकं, पदे बोधकता विद्यते, एवञ्च पदनिष्ठबोधकता एव शक्तिः। घटादिपदार्थबोधे इदानीं घटपदार्थज्ञानं यदि अपेक्ष्यते, पश्यतु, तत्र लोके कुत्रचित् कारणं यदि स्यात् तर्हि कार्यं स्वतः भवेत्। यदि वह्निः स्यात् तर्हि दाहः स्वतः भवेदेव। कारणं यदि स्यात् तर्हि कार्यं स्वतः स्यात्, परन्तु सर्वत्र तथा न। यदि कारणं स्यात् तर्हि अवश्यं कार्यं स्यात् इति न, कारणं कारणत्वेन ज्ञातं स्यात्। इदमेव कारणम् इति, इदानीं यदि इदमेव कारणम् इति कारणज्ञानं यदि स्यात् तदानीमेव कार्यज्ञानरूपकार्यं भवति इत्युक्ते स्वरूपतः तस्य बोधकत्वं न। उदाहरणम्, इदानीं वह्निः अस्ति, वह्निः कारणं, कस्य कारणम् इत्युक्ते दाहस्य कारणं। वह्निः अस्ति इति न जानाति, तथापि वह्निः दहति। वह्निः अस्ति इति जानाति, तदापि वह्निः दहति। अयम् एकः, तत् त्यजतु, अन्यत् पश्यतु। घटः इति शब्दः, अयं शब्दः किं करोति? घटपदार्थविषयकज्ञानं जनयति। घटपदार्थविषयकज्ञानं जनयति, घटपदार्थं न जनयति। पदार्थं तावत् कुलालः एव जनयति, घटपदार्थविषयकज्ञानं जनयति घटपदं। परन्तु घटपदं अस्ति इति कारणादेव घटपदार्थविषयकज्ञानं न जनयति। घटपदार्थविषयकज्ञानं प्रति घटपदं कारणमिति कारणत्वज्ञानं स्यात्, तदानीमेव घटपदं तावत् घटपदार्थविषयकज्ञानं जनयति। वह्निवत् नास्ति, ज्ञातं स्यात् कारणम्। अथवा किं भवति? तेलुगुभाषा विद्यते, तेलुगुभाषायाम् एकः शब्दः विद्यते। तेलुगुभाषायां विद्यमानस्य शब्दस्यापि घटमु इति वदतु, घटमु इति शब्दस्यापि घटः घटपदार्थविषयकज्ञानजनकत्वं विद्यते, ज्ञानजननं प्रति कारणत्वं तस्य विद्यते। अहं तावत् तेलुगुभाषां न जानामि, घटमु इति प्रयुङ्क्ते, तदानीमपि मम किं स्यात्? घटज्ञानं स्यात्, परन्तु लोके न भवति। परन्तु तर्हि तत्र किम् अपेक्षते? घटमु इति अयं शब्दः घटपदार्थविषयकज्ञानजननं प्रति, ज्ञानबोधं प्रति अयं शब्दः कारणम् इति कारणत्वेन तद्वदति। घटादि आदिशब्दं त्यजतु, घटपदार्थबोधं प्रति बोधकतारूपपदशक्तिज्ञान कार्यकारणभावस्य इव विशिष्टवाक्यार्थबोधे। तर्हि अत्र पश्यतु किं वदति इत्युक्ते, पृथक् पृथक् एव इदानीं मुख्यं विषयं प्रतिपादयति। इत्युक्ते इदानीं कश्चन शिशुः विद्यते, सः तावत् 0 इति पठति, गणितं पठति। 0 इत्युक्ते 0 नाम 0 इति जानाति, 1 इत्युक्ते 1 इति जानाति। प्रथमदिने तं पाठयति, द्वितीयदिने पाठयति। 1 0 0 इति लिख्यते, सः किं पठेत्? 100 इति न पठेत्, 1 0 0 इत्येव पठेत्। एवञ्च
पृथक् पृथक् तस्य वाल्यू विद्यते इति जानाति, समुदाये किञ्चित् वाल्यू विद्यते इति न जानाति सः। एवञ्च अस्माकं तत्र बहवः न्यायाः तत्तत् स्थलानुरोधेन भिद्यन्ते। अवयवे याः शक्तयः सन्ति ताः एव पर्याप्ताः। अवयवे विद्यमानशक्तीनां समुदायः यदि कश्चन उद्भवति तर्हि समुदायशक्तिः भवेत्। पृथक् समुदायशक्तिः इति एका नास्ति इति कश्चन पक्षः, परन्तु सः सर्वत्र न। इदानीं पश्यतु, 10 पुरुषाः सन्ति, 10 अपि पुरुषेषु तत्र 50 किलो भारपर्यन्तं वोढुं शक्तिः विद्यते। एकैकस्मिन्नपि तथा शक्तिः विद्यते। तर्हि मिलित्वा किं कर्तुं शक्नुवन्ति? 50 इंटू 10 500 किलो विद्यते किल, तत्सर्वं तादृश भारपरिमितं भारविशिष्टं रथं वोढुं ते शक्नुवन्ति। यदि तत्र 1000 किलो स्यात् तर्हि तत्सर्वं वोढुं यदि प्रभवन्ति वा? नूतना शक्तिः न भवति। पृथक् पृथक् या शक्तिः सा एव शक्तिः। सङ्गे शक्तिः कलौ युगो इति नूतना शक्तिः आगच्छति वा? न, सा एव शक्तिः स्यात्। उत्साहः स्यात्, उत्साहेन शक्तिः स्यात्, परन्तु शक्तिः किन्निष्ठा? तन्निष्ठा एव। नूतनतया समुदाये कार्य, यथा वा हारतिविषये मया उदाहरणं दत्तं। पृथक् तावत् श्वेतवर्णः, पृथक् हरितवर्णः, पीतवर्णः, मेलनेन रक्तवर्णः भवति। अयं न्यायः सर्वत्र न। एवञ्च पृथक् पृथक् काचन शक्तिः अस्ति इति अङ्गीकर्तव्या। कम्बुग्रीवादिमत्पदार्थ विषयक ज्ञान जननं प्रति कारणत्वं घट इत्यत्र विद्यते इति ज्ञाते एव सः शब्दः कम्बुग्रीवादिमत्पदार्थ विषयक बोधं जनयेत्। तद्वत् घटकर्मकम् आनयनं किं? घटकर्मकम् आनयनम् इति एतादृश वाक्यार्थ विषयक ज्ञानं यदि अस्माकं स्यात् तर्हि घटकर्मक आनयन रूप वाक्यार्थ विषयक ज्ञान जननं प्रति कारणं कुत्र विद्यते इति ज्ञेयं। घटमानय इति संपूर्ण समुदाये विद्यते इति ज्ञानम् अपेक्ष्यते। ज्ञानं नास्ति, स्वतः सः करोति इति न। ज्ञाते सत्येव मया उक्तं किल, कुत्रचित् कारणत्वज्ञाने सत्येव காரணம் வித்தியதே, பரந்து காரணத்துவ ஒன்றை தெரியும்டா, நீ தான் அந்த ஆள்னு எனக்கு தெரியாதுன்றான். 24 இவனோட தான் நான் ட்ராவல் பண்ணிட்டு வந்தேன், ஓ இவன் தான் அந்த லூஸான்னு தெரிஞ்சிருக்காதேன்றான். அவன் தெரிஞ்சிருந்தா முதல்ல போட்டு தள்ளுறப்பனே ஏதோ சொல்கிறான் அவன். அப்போ ஏவஞ்ச கேவலம் உபஸ்திதி காரணம் ந பவதி, தத்வேன ஞானம் அபேக்ஷியதே. अत्रापि एवमेव. इतः पूर्वं त्वया किं चिन्तितं? पृथक् पृथक् पदार्थेषु शक्तिः विद्यते वा? आम्. तर्हि तेषां मेलनेन वाक्ये शक्तिः भवति इति उक्तं किल, तत् कथं भवति? किं कारणम् इत्युक्ते पृथक् पृथक् पदार्थैः, पृथक् पृथक् पदैः, पदार्थैः न, पृथक् पृथक् पदैः यः यत् ज्ञानं जातं तस्य ज्ञानस्य स्वरूपम् अन्यथा विद्यते. घटः नाम घटः कर्ता, घटं घटः कर्म, घटकर्म आनयनम् इति पृथक् पृथक्. अस्माकं तावत् घटकर्मकम् आनयनम् इति एवं बोधः. तर्हि पृथक् पृथक् पदार्थैः यः बोधः सः पर्याप्तः. पृथक् पृथक् पदैः यः बोधः सः पर्याप्तः नास्ति. वाक्याति यः बोधः तत्र कश्चन अंशः अधिकः दृश्यते. एवञ्च अधिक अंशविशिष्टस्य अर्थस्य बोधने
समर्थः तत् समर्थं तत् वाक्यमिति ज्ञानम् अपेक्ष्यते। तर्हि वाक्यशक्त्यपेक्षया पृथक् पदशक्त्यपेक्षया पृथक् वाक्यशक्तिः अङ्गीकर्तव्या। तर्हि पृथक् वाक्यस्फोटः अङ्गीकर्तव्यः। इतः पूर्वं तावत् प्रतिपादनसमये वैयाकरणः अवैयाकरणः पदं जानाति पदान्तं जानाति इत्येवं रीत्या एव इंट्रोडक्षन् कृतम्। इदानीं तावत् न तत्पर्याप्तम्, अर्थे वैलक्षण्यं विद्यते, बोधे वैलक्षण्यं विद्यते इति कारणात् शक्तिः अपि विलक्षणा तत्र तत्र अङ्गीकर्तव्या। घटादिपदार्थबोधे बोधगतारूपपदशक्तिज्ञानकार्यकारणभावस्य इव इत्युक्ते तादृश घटादिपदार्थबोधरूपकार्यं प्रति घटादिपदार्थविषयकबोध जननरूपकार्यज्ञानं घटपदे यथा वा अभ्युपगन्तव्यं तद्वदेव विशिष्टवाक्यार्थबोधे। विशिष्ट इत्युक्ते एकस्मिन् पदार्थे अनेकेषाम् अर्थानाम् अन्वयः विशेषणत्वेन अन्वयः, एवञ्च अनेकपदार्थविशिष्टः एकपदार्थः, तदेव विशिष्टार्थबोधे पदसमभिव्याहाररूपवाक्यनिष्ठबोधकतारूपवाक्यशक्तिज्ञानस्यापि हेतुत्वं कल्पनीयम्। वाक्यं किं रूपं? पदसमभिव्याहाररूपवाक्यं। तादृशवाक्यनिष्ठ तस्मिन् वाक्ये किम् अस्ति? बोधकता विद्यते। बोधकता वाक्यनिष्ठबोधकता एव किमित्युच्यते? वाक्यशक्तिः इत्युच्यते। वाक्यशक्तिः विद्यते इति न, वाक्यशक्तिः विद्यते इति तव ज्ञानमपेक्षते। वाक्यशक्तिज्ञानस्यापि हेतुत्वकल्पनात् अर्थोपस्थापकज्ञानविषयकशब्दवृत्तिज्ञानकारणत्वस्यैव शक्तित्वात्। ज्ञानकल्पनात् हेतुत्वकल्पनात् वाक्यस्फोटः किम् अङ्गीकर्तव्यः इति स्वीकुरु। तदनन्तरम् अयम् अन्यः विषयः। शक्तिः नाम का इति पृष्टे तद्वदति अर्थोपस्थापक ज्ञानविषय शब्दवृत्तिज्ञानकारणत्वस्यैव शक्तित्वात्। शक्तिः नाम का इत्युक्ते अर्थोपस्थापक अनन्तरं पश्यामः वा एतत् का नाम शक्तिः इति वदति। अनन्तरं पश्यामः। श्रीगुरुभ्यो नमः।